तमाश्रये। ॐ विराजमेपतेरात्मा जजमानो वरुन्धे एकादश गजका लभ्यन्ते एकादशाक्षरा दृष्टुपो दृष्टवा पजवः पशुरेवा वरुन्धे वैश्वदेवो वा अश्वः नानादेवत्या पजवो भवन्ति अश्वत्थतर्वत्नाय नानारूपा भवन्ति तस्मान्नानारूपा पजवः बहुरूपा भवन्ति तस्मात् बहुरूपा पजव समृद्धि। हरि ओम। कमलादन्तरिमहां तो न गृह्णन्तु शतमानं भवति शताय पुरुषशतेन्द्रियम् आयुष्येवेन्द्रिये प्रतिष्ठति सुमङ्गलीरिजं वधूरिमां तमेत वच्यता सौभाग्यमत्ते दत्तायाधात्वं विपरेतना धान्यं धनं पशुं बहुकीर्तिलाभं शततं वत्सरं दीर्घमायोः।